Yes, Prabhuji. Yes. Thank you, Angel Mataji. Hare Krishna. We are learning Lakshmi Ashtakam from Padma Purana. We are in the 8th verse. We have learnt it in the prose mode. We have to learn in the tune. So all of you repeat after me. Shvetambaradhare Devi. श्वेताम्बरधरे देवी Shvetambaradhare Devi. श्वेताम्बरधरे देवी नानालङ्कारभूषिते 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 जगत्स्थिते जगन्मातः जगत्स्थिते जगन्मातः जगत्स्थिते जगन्मातः जगत्स्थिते जगन्मातः महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमस्ते महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते श्वेताम्बरे देवी नाना अलङ्कारभूषिते श्वेताम्बरधरे देवी नानालङ्कारभूषिते श्वेताम्बरे देवी नाना अलङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते जगत्स्थिते Jagatite Jagannatar Mahalakshmi जगन्माता Namostute. जगत्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते जगत्स्थिते Jagatite जगन्माता Mahalakshmi महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते Svetambar जगन्मातर्महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी Nana नानालङ्कारभूषिते Jagastite Jagannatar जगन्माता Mahalakshmi महालक्ष्मी Namostute. नमस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते Svetambar श्वेताम्बरधरे Devi देवी Nana Lankar Bhusite नानालङ्कारभूषिते Janmatar जगन्माता Mahalakshmi महालक्ष्मी Namostute. नमोस्तुते Verse number 9. Now rest of the shlokas are in the form of Falashruti. Mahalakshmyashtakam. महालक्ष्म्यष्टकम् थोड़ा सा शब्द डिफिकल्ट है, श भी आधा है, म भी आधा है. ओके, महालक्ष्म्यष्टकम महालक्ष्म्यष्टकम् अष्टकम् स्तोत्रम स्तोत्रम् यः पठेद् यः पठेत् भक्तिमान् नरः भक्तिमान् नरः सर्वसिद्धिं सर्वसिद्धिम् अवाप्नोति अवाप्नोति राज्यं राज्यम् प्राप्नोति प्राप्नोति सर्वदा. सर्वदा महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः. सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा. प्राप्नोति सर्वदा महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः
सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। महालक्ष्म्यष्टकं स्तोत्रं भक्तिमान् नरः सिद्धिप्राप्नोति राज्यं प्राप्नोति सर्वदा. Translation: He who recites this Mahalakshmi Ashtakam Stotram with devotion, surrendering to her, will attain all accomplishments, including the final liberation and prosperity, both inner and outer, always when she herself directs our lives. Let us learn in the tune. Mahalakshmyashtakam stotram. महालक्ष्म्यष्टकं स्तोत्रं Mahalakshmyashtakam stotram. महालक्ष्म्यष्टकं स्तोत्रं Yappatet bhaktiman naraha. पठेत् भक्तिमान् नरः Yappatet bhaktiman naraha. भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। राज्यं राज्यं प्राप्नोति सर्वदा। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् Verse number 10. एककाले पठेन् नित्यं महापाप विनाशनम् द्विकालं यः पठेन् नित्यं धनधान्य समन्वितः। एककाले पठेन् नित्यं महापाप विनाशनम् द्विकालं यः पठेन् नित्यं धनधान्य समन्वितः। एककाले पठेन् नित्यं महापाप विनाशनम्।
एककाले पठेन् नित्यं महापापविनाशनम् द्विकालं य पठेन् नित्यं धनधान्य समन्वितः द्विकालं य पठेत् नित्यं धनधान्यसमन्वितः एककाले पठेन् नित्यं महापापविनाशनं द्विकालं य पठेन् नित्यं धनधान्य समन्वितः एककाले पठेन् नित्यं महापापविनाशनं द्विकालं य पठेन् नित्यं धनधान्यसमन्वितः. Reciting this once every day, representing the first outcome, will destroy great sins. First, our gross sins need to get destroyed by her power for the purity to emerge. Reciting this twice every day, representing the second outcome, will bestow wealth and food grains by our effort in the path of dharma. Let us learn in the tune. Ekakale pathen nityam. एककाले पठे नित्यम् Ekakale pathen nityam. एककाले पठे नित्यम् Mahapapa vinashanam. महापापविनाशनम् Mahapapa vinashanam. महापापविनाशनम् Trikalam ya pathen nityam. द्विकालं यपठे नित्यम् Trikalam ya pathen nityam. द्विकालं यपठे नित्यम् Dhanadhanya samanvitaha. धनधान्यसमन्वितः Dhanadhanya samanvitaha. धनधान्यसमन्वितः Ekakale pathen nityam mahapapa vinashanam. एककाले पठे महापापविनाशनम् Ekakala pathen nityam mahapapa vinashanam. एककाले पठे महापापविनाशनम् Trikalam ya pathen nityam dhanadhanya samanvitaha. द्विकालं यपठे धनधान्यसमन्वितः Trikalam ya pathen nityam dhanadhanya samanvitaha. द्विकालं यपठे धनधान्यसमन्वितः Ekakale pathen nityam mahapapa vinashanam. Dvikalam ya pathen nityam dhanadhanya samanvitaha. एककाले पठे नित्यं महापापविनाशनम् द्विकालं यपठे नित्यं धनधान्यसमन्वितः Ekakale pathen nityam mahapapa vinashanam. Dvikalam ya pathen nityam dhanadhanya samanvitaha. एककाले पठे नित्यं महापापविनाशनम् द्विकालं य पठे नित्यं धनधान्यसमन्वितः. Verse number 11. Trikalam यः pathen nityam mahashatru vinashanam. Mahalakshmir महालक्ष्मीर् bhaven nityam prasanna varada shubha. Trikalam ya pathen nityam mahashatru vinashanam. विनाशनम् Mahalakshmir bhaven nityam prasanna varada shubha.
प्रसन्ना वरदा शुभा शुभा त्रिकालं य पठेन्नित्यं महाशत्रुविनाशनम् त्रिकालं त्रिकालं यपठेत् नित्यं महाशत्रुविनाशनम् महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा लक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा वरदा शुभा त्रिकालं य पठेन्नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा त्रिकालं नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यं वरदा शुभा वरदा शुभा Reciting this thrice every day, representing the third outcome, will destroy great enemies, including our powerful, subtle inner enemies, which form the final hindrance from progressing towards liberation. Finally, nearing liberation with a pure mind, we find Devi Mahalakshmi in her eternal gracious form, in her eternal boon-giving grace and auspicious presence within us. Trikalam yapathen nityam त्रिकालं यपठेन्नित्यं Trikalam yapathen nityam त्रिकालं यपठेन्नित्यं Mahashatru vinashanam महाशत्रुविनाशनम् Mahashatru vinashanam महाशत्रुविनाशनम् Mahalakshmir bhaven nityam महालक्ष्मीर्भवेन्नित्यं Mahalakshmir bhaven nityam महालक्ष्मीर्भवेन्नित्यं Prasanna varada shubha शुभा Prasanna varada shubha वरदा शुभा Trikalam yapathen nityam mahashatru vinashanam त्रिकालं यपठेत् महाशत्रुविनाशनम् Trikalam yapathen nityam mahashatru vinashanam त्रिकालं कालं यपठेत् महाशत्रुविनाशनम् Mahalakshmir bhaven nityam prasanna varada shubha महालक्ष्मी भवेत् नित्यं प्रसन्ना वरदा शुभा Mahalakshmir bhaven nityam prasanna varada shubha महालक्ष्मी भवेत् नित्यं प्रसन्ना वरदा शुभा Trikalam yapathen nityam mahashatru vinashanam Mahalakshmir bhaven nityam prasanna varada shubha त्रिकालं यपठेत् नित्यं महाशत्रुविनाशनम् महालक्ष्मी भवेत् नित्यं प्रसन्ना वरदा शुभा Trikalam yapathen nityam mahashatru vinashanam Mahalakshmir bhaven nityam prasanna varada shubha त्रिकालं यपठेत् नित्यं महाशत्रुविनाशनम् महालक्ष्मी भवेत् प्रसन्ना वरदा शुभा Hare Krishna. Just scroll. Anything else is there? Okay. Iti Shri Mahalakshmi Ashtakam Sampurnam. इति श्री महालक्ष्मी संपूर्णम् Hare Krishna. I will now chant verse 8 to 11 in the revision mode. All of you simply listen. What we learned today, I am chanting once, all of you listen. Shvetambaradhare Devi Nanalankara Bhushite Jagatstite Jaganmatar Mahalakshmi Namostute
महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। इति श्री महालक्ष्मी अष्टकं संपूर्णम्। All of you repeat after me. हरे कृष्णा कृष्ण कृष्ण हरे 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 कृष्णा कृष्णा हरे कृष्णा कृष्ण हरे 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 राम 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 हरे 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 राम हरे हरे राम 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 राम